हरिः ओम् नमः सर्वेभ्यः। भाषापाकः प्रथमः इत्यस्यद्य त्रयोदशः पाठः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। विभक्तिविचारः इति प्रकरणम् अधीयमानमस्ति। अस्य प्रकरणस्य अवशिष्टान् पाठान् दृष्ट्वा अद्यैव अस्य प्रकरणस्य समापनम् अपि करिष्यामः। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 24 पाठः इति शब्दस्य वाक्ये प्रयोगः कथं भवति इत्यस्मिन् विषये किञ्चित् स्पष्टीकरोति। तत्र वस्तुतः भाषायाम् इति शब्दस्य अनेके अर्थाः सन्ति, परन्तु तत्र अस्माकम् अध्ययनार्थं प्रामुख्येन त्रयः अर्थाः द्रष्टव्याः। तत्र आदौ ग्रन्थस्य अन्ते विद्यमानः इति अयं शब्दः समाप्तिं प्रदर्शयति। सरलः अर्थः, यथा सम्पूर्णं विष्णुसहस्रनामस्तोत्रं पठ्यते, तदनन्तरम् इति विष्णुसहस्रनामस्तोत्रं सम्पूर्णम्, इति रामरक्षास्तोत्रं सम्पूर्णम्, इति लघुसिद्धान्तकौमुदी सम्पूर्णा। अनेन प्रकारेण ग्रन्थस्य अन्ते विद्यमानः इति शब्दः समाप्तिं दर्शयति। वाक्यस्य यथोक्तं निर्देशार्थं, सिम्प्लि टु कोट् अ स्टेट्मेंट, इति अयं शब्दः प्रयुक्तः दृश्यते। सत्यं वद धर्मं चर इति उपनिषद् वदति, कर्मण्येवाधिकारस्ते इति भगवद्गीता वदति. So typically we write these things in double quotes or single quotes and then say iti and then continue the actual thing that we want to talk. These two are more common usages, and then there is a third one which we actually want to focus on. कस्यचन विषयस्य निर्देशं कर्तुम् इति अयं शब्दः संस्कृते विशिष्टरूपेण प्रयुज्यते। उदाहरणानि पश्यामः। सः सामान्यः इति भवान् न चिन्तयतु। सो सः सामान्यः इति कश्चन विषयः, दिस् पर्टिक्युलर् टॉपिक should not be thought by you. कार्यकर्ता भूमिः शय्या इति भावयेत्। भूमिः शय्या, the land itself is the bed for them. कृष्णः काकः अपि पुत्रः सुन्दरः इति एव मन्यते. A crow can be black, but he still thinks his son is beautiful. पुत्रः सुन्दरः इति तत्र विषयः, तादृशं विषयं कृष्णः काकः मन्यते. दुर्जनाः गुणान् अपि दोषाः इति एव भावयन्ति. एतेषु सर्वेषु अपि उदाहरणेषु कश्चन विषयः अस्ति, तस्य इति अनेन शब्देन निर्देशं कृत्वा वाक्ये प्रयोगः क्रियते. अनेन प्रकारेण इति शब्दस्य यदा प्रयोगः क्रियते तदा तत्र कश्चन एकः नियमः अस्माभिः ज्ञेयः. एतादृशेषु प्रयोगेषु इति शब्दस्य अन्वयः येन सह भवति तस्य नित्यं प्रथमा विभक्तिः एव भवति. सः सामान्यः, दिस् इस् प्रथमा. दोषाः, दिस् इस् प्रथमा. पुत्रः सुन्दरः, भूमिः शय्या. In other words, everything that has been put under the quotes should be in the prathama vibhakti. अतः तं सामान्यम् इति भवान् न चिन्तयतु, एतादृशाः प्रयोगाः अनुचिताः सन्ति. इति अयं शब्दः यदि न प्रयोक्तव्यः तर्हि तत्र तं सामान्यं न चिन्तयतु इति प्रयोगः करणीयः. So if you want to use the word iti, there must be prathama. If you don't want to use the word iti, there must be the appropriate karaka. So atra tam samanyam na chintayatu ityatra karma karakam asti, atah dvitiya vibhaktihi prayujyate.
अस्यैव नियमस्य किञ्चित् विस्तरेण चिन्तनं कृत्वा अन्यानि उदाहरणानि पश्यामः. सो इति शब्दस्य अन्वयः यैः शब्दैः सह भवति तेषां सर्वेषां प्रथमा विभक्तिः प्रयुज्यते. किम् उदाहरणम् अस्माभिः दृष्टं? सः सामान्यः इति भवान् न चिन्तयतु. अत्र किमस्ति? इति, this word is in the context of सः सामान्यः. So सः सामान्यः has been put under the quotes. इति अस्य शब्दस्य अन्वयः सः सामान्यः इत्यनेन सह भवति, अतः उभयोः शब्दयोः प्रथमा प्रयुज्यते. But you can also rewrite this statement, तं सामान्यः इति भवान् न चिन्तयतु. अत्र अस्माभिः किं कृतम्? इति अस्य शब्दस्य अन्वयः केवलं सामान्यः इत्यनेन अस्ति. The word samanyah is in the quote and that has a direct relationship with iti. Tam bhavan na chintayatu is the part of the original sentence. Atah atra iti shabdasya अन्वयः सामान्यः इत्यनेन सह भवति, अतः तस्यैव प्रथमा विभक्तिः विधीयते. तम् इति शब्दस्य वाक्यसन्दर्भम् अनुसृत्य कर्मपदम् अतः द्वितीया भवति. So observe what we did. Essentially, saha samanyah was inside a quote. We removed saha outside the quote and we put a proper vibhakti on it. In the same way, the word samanyah can also be pulled out of the quote and we put a proper vibhakti on it. When the quote becomes empty, the word iti can be removed, thereby giving tam samanyam bhavan na chintayatu. अत्र किमस्ति? इति अयं शब्दः एव न वर्तते. तम् इति द्वितीयायां, सामान्यम् इति तृतीयायां. Therefore, when both the words are in the quotes, both of them have anvaya with iti, both of them are in prathama. When saha gets pulled out, it has no more anvaya with the iti, so it goes into whichever vibhakti is appropriate for the bigger sentence, dvitiya in this case. When even the samanya gets pulled out, both of them become dvitiya, tam samanyam. The quotes are empty, iti can be removed, tam samanyam bhavan na chintayatu. अनेन प्रकारेण एकस्यैव शब्दस्य त्रिभिः प्रकारैः प्रयोगः कर्तुं शक्यते. अन्यानि अपि कानिचन उदाहरणानि. रामः जननी जन्मभूमिः इति भावयति. रामः जननीं जन्मभूमिः इति भावयति. रामः जननीं जन्मभूमिं भावयति. Pick out the words out of the quote one by one and put the appropriate vibhakti on it. Usually it will be the karma pada, so dvitiya vibhakti. कार्यकर्ता भूमिः शय्या इति भावयेत्. कार्यकर्ता भूमिं शय्या इति भावयेत्. कार्यकर्ता भूमिं शय्यां भावयेत्. काकः पुत्रः सुन्दरः इति मन्यते. काकः पुत्रं सुन्दरः इति मन्यते. काकः पुत्रं सुन्दरं मन्यते. अनेन प्रकारेण इति अस्य शब्दस्य विषयनिर्देशार्थं यदा प्रयोगः भवति तदा तिसृभिः पद्धतिभिः तस्य निर्देशः वाक्ये प्रयोगः भवितुम् अर्हति. अत्र इति अस्य शब्दस्य योगे प्रथमा विभक्तिः भवति इति यद् मया उक्तं तस्य कश्चन शास्त्रविषयः अपि भवतां पुस्तके निर्दिष्टः अस्ति. So again, this is a side discussion, not related to the core topic. Parantu tatra pustake asti atah vadami. We will not focus on this topic. Nipatena abhihite karmani na karma vibhaktihi iti kaschana niyamaha vyakarane वस्तुतस्तु वामनस्य काव्यालंकार सूत्रे विद्यते. निपातेन अभिहिते कर्मणि न कर्म विभक्तिः. The real meaning of this sentence and various examples are completely out of scope. The only thing that I want to explain right now is iti asya shabdasya तथा च अपि अस्यापि शब्दस्य येन सह अन्वयः क्रियते तस्य नित्यं प्रथमा विभक्तिः भवति.
This is the takeaway message of this statement for the current discussion. Everything else about this rule is out of scope for now. अतः अमुम नारदः इति अबोधि सः शिशुपालवधे अस्ति. Without the iti, it will be amum naradam abodhi saha. When amum also gets put inside the quotes, it will be ayam naradaha or asau naradaha iti abodhi saha. Similarly, Visha Vrukshaha api samvardhya swayam chetum asampratam. Very beautiful line from Kumara Sambhava. Visha Vruksha, a tree full of poison. If you have given water to it and because of your effort it has grown, it is not correct for you to cut it even if it is a Visha Vruksha. Iti atra ashayah. विषवृक्षः अपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतम्. अत्रापि विषवृक्षः अपि तत्र विषवृक्षः इति वस्तुतः द्वितीयायां भवेत्, परन्तु अपि इत्यस्य उपस्थितौ प्रथमा एव भवति. This is the underlying rule which we used in this particular example where we applied prathama vibhakti on Ramaha Janani Janmabhumihi iti bhavayati and so on. By the way, there is one point. These quotes and all that are not necessary. So this is not like writing is not dictated by grammar. So whether you write quote or whether you don't write quote has nothing to do with the grammar. For example, here also amum naradaha iti abodhi. There are no quotes and it doesn't really matter. लेखन सौलभ्यार्थं तत्र कोट्स इति निर्दिश्यते चेत् दोषः नास्ति, परन्तु कोट्स एव भवेत्. Without quotes you cannot have the statement. There is no such rule because how will you speak the quotes? Vyakarana is about speaking rather than writing. So when you simply say Ramaha Janani Janmabhumihi iti bhavayati, your statement itself indicates that there are quotes over here. Special quotes are not required. I wrote them on the slide only for extra clarification. अनेन प्रकारेण अत्र अस्मिन् पाठे इति अस्य शब्दस्य वाक्ये कथं प्रयोगः भवति, तथा च तत्र प्रथमा विभक्तिः कुत्र विधीयते इत्यस्मिन् विषये चर्चा कृता वर्तते. अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 24 पाठः समाप्तः. भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः चतुश्चत्वारिंशः च पाठः इत्येतयोः पाठयोः मध्ये स्वागतम् इति शब्दस्य वाक्ये कथं प्रयोगः भवति इत्यस्मिन् विषये स्पष्टीकरणं दत्तमस्ति. तत्र स्वागतम् इत्यस्य कः अर्थः? सु प्लस आगतम् इति स्वागतम्. आगतम् इत्यत्र भावे क्त प्रत्ययः अस्ति. आगतम् इत्यस्य अर्थः आगमनम्. सु इत्यस्य अर्थः शोभनम्, प्लेजेंट और से ऑस्पिशियस. अतः स्वागतम् इत्युक्ते शोभनम् आगमनम्, auspicious entrance, auspicious arrival, pleasant arrival iti atrashayah. Shobhanam agamanam iti swagatam. Now the point is, when somebody comes in, it is the host, it is we who says swagatam. Technically, the shobhanam agamanam is done by the person who comes. We are just standing. However, still we say swagatam. Agamanam is not done by us. Ataha swagatam ityukte shobhanam agamanam iti asmabhihi katham prayoktavyam asmakam mukhe tat katham sanyujyate iti chet ayam shabdaha swagatam iti samanya rupena vadami kathayami ब्रवीमि व्याहरामि इत्येतैः क्रियापदैः सह प्रयुज्यते. व्याहरामि सः एव अर्थः, टू स्पीक, टू
nouns. अतः स्वागतं वदामि इति वक्तव्यम्. When we typically say swagatam, the intended meaning over there is swagatam vadami. Bhavatah agamanam shobhanam asti. Your arrival is auspicious is what I am announcing. Bhavatah agamanam shobhanam asti iti vadami. No chet swagatam iti shabdam vadami iti atra ashayah. अनेनैव प्रकारेण स्वागतं कथयामि, स्वागतं ब्रवीमि, स्वागतम् उच्यते, स्वागतम् आह इत्येते सर्वे प्रयोगाः भवितुम् अर्हन्ति. साहित्ये अपि मेघदूते प्रायेण सर्वैः ज्ञायते. प्रीतः प्रीति प्रमुखवचनं स्वागतं व्याजहार. व्याजहार इत्यत्र व्याहरामि वि प्लस आ प्लस हर इति धातुः अस्ति. स्वागतम् उक्तवान् इति आशयः. स्वागतेन उक्तौ विष्टरे सन्निषीदतुः. स्वागतेन उक्तौ तत्रापि स्वागतं वदति इति आशयः अस्ति. प्रान्तीयभाषासु अस्माभिः कः प्रयोगः दृश्यते? स्वागतकर्ता हूँ, स्वागतं करोमि इति प्रयोगः प्रान्तीयभाषासु दृश्यते. तादृशः साक्षात् अर्थः संस्कृते न भवितुम् अर्हति. If you verbatim translate that swagatam karomi, what would it mean? I make your arrival auspicious. What does it mean? That without me it was not auspicious. This is not the intended meaning. Ataha swagatam karomi iti prayogaha tadrishaha with the direct meaning as it appears on the face. Tadrishaha na yujjate. Parantu धातूनाम् अनेकार्थाः सन्ति. To be specific, kru dhatu has more than 100 meanings listed in books. अतः धातूनाम् अनेकार्थाः सन्ति इति विचिन्त्य करोति इति शब्दस्य कथयति इत्येव अर्थः स्वीक्रियते. अतः स्वागतं करोमि इत्यत्र स्वागतं कथयामि इति अत्र अर्थं स्वीकृत्य प्रयोगस्य साधुत्वं वक्तुं शक्यम्. अतः स्वागतं करोमि इत्यस्य अत्र असाधुता उक्ता नास्ति, परन्तु सः प्रयोगः तादृशः मूले अर्थे औचित्यं न वहति, अपि तु स्वागतं कथयामि इत्यस्मिन् अर्थे तस्य प्रयोगः भवितुम् अर्हति, तस्य प्रयोगः ज्ञेयः. उदाहरणानि सन्ति महाभारते. ततः अस्याः स्वागतं कृत्वा व्यादिश्य च वरासनम्. पूर्वमेघे शुक्लापाङ्गैः सजलनयनैः स्वागतीकृत्य केकाः क्रुधातुना सह प्रयोगः अस्ति. अस्मिन्नेव सन्दर्भे चारुदेवशास्त्रिभिः अयं विषयः स्पष्टरूपेण उक्तः अस्ति. करोति इति अत्र व्याहरणे वर्तते. व्याहरण is to speak. करोति स्वागतं करोति इत्यत्र विद्यमानः करोति इति शब्दः स्वागतं वदति, स्वागतं कथयति, स्वागतं व्याहरति इत्यस्मिन् अर्थे वर्तते इति अत्र चारुदेवशास्त्रिभिः अपि स्पष्टीकृतम् अस्ति. अग्रे अस्यैव स्वागतम् इति शब्दस्य वाक्ये प्रयोगः कथं भवति इत्यस्मिन् विषये किञ्चित् जानीमः. तत्र मुख्यः नियमः स्वागतम् इति शब्दस्य येन सह अन्वयः तस्य चतुर्थी विभक्तिः भवति. सर्वेभ्यः स्वागतं व्याहरामि. साहित्ये अपि बहुत्र प्रयोगाः दृश्यन्ते. तस्मै स्वागतं व्याजहार इति मेघदूते. युगबाहुभ्यः वः चतुर्थी बहुवचनं. युगबाहुभ्यः वः स्वागतम् इति कुमारसम्भवे अस्ति. स्वागतं देव्यै इति मालविकाग्निमित्रम् इत्यत्र निर्दिष्टमस्ति. तत्रैव मल्लिनाथेन स्पष्टीक्रियते क्रियाग्रहणम् अपि कर्तव्यम् इति सम्प्रदानात् चतुर्थी. कर्मणायमभिप्रैति स सम्प्रदानम् इति मूलं सूत्रं. तत्र क्रियया यदन्वेति तदपि सम्प्रदानम् इति भाष्यकारेण उक्तमस्ति.
तस्यैव निर्देशः अत्र बल्लिनाथेन क्रियते। क्रियाग्रहणम् अपि कर्तव्यम् इति नियमेन सम्प्रदाने चतुर्थीः, अतः अत्र चतुर्थी विभक्तिः साधुत्वं प्राप्नोति। Again, this is a little advanced topic, not required for भाषा पाक 1. मुख्य रूपेण अत्र चतुर्थी विभक्तिः भवति, तत्र क्रियाग्रहणम् अपि कर्तव्यम् इति महाभाष्ये विद्यमानं वाक्यं सन्दर्भरूपेण ज्ञापकरूपेण स्वीक्रियते इत्येव अत्र पर्याप्तम्। किञ्च कुत्रचित् द्वितीया विभक्तेः षष्ठी विभक्तेः अपि प्रयोगः पण्डितैः कृतः दृश्यते। तादृशं तत्र विशिष्टरूपेण कुत्रापि लिखितं नास्ति, परन्तु तत्र कर्मत्वं स्वीकृत्य द्वितीया विभक्तेः प्रयोगः, नो चेत् सम्बन्धसामान्यत्वं स्वीकृत्य षष्ठी विभक्तेः प्रयोगः इति सर्वं कृतः दृश्यते। स्वागतम् आर्यस्य इति मृच्छकटिके अस्ति। अत्र किमस्ति? आर्यस्य इत्युक्ते आर्यसम्बन्धि स्वागतम् इति सम्बन्धं स्वीकृत्य सम्बन्धविवक्षायाम् अत्र षष्ठी विभक्तिः प्रयुज्यते। भट्टिकाव्ये परिघोरुभुजान् आह हसन्ति स्वागतं कपीन्। सो कपीन् स्वागतम् आह, अत्र द्वितीया विभक्तिः अस्ति। कथम् अत्र द्वितीया विभक्तिः साधुत्वं प्राप्नोति? वद इति धातुः द्विकर्मकः अस्ति। गुहयाच पच दण्ड रुधि प्रच्छिचे ब्रु शासुजी मथमुषाम्। वद इति धातुः द्विकर्मकः अस्ति, अतः कपीन् स्वागतम् आह इति प्रयोगः अत्र साधुत्वं प्राप्नोति। अनेन प्रकारेण द्वितीया विभक्तिः अपि प्रयुक्ता दृश्यते, षष्ठी विभक्तिः अपि प्रयुक्ता दृश्यते, मुख्यरूपेण चतुर्थी विभक्तिः तु अस्ति एव। अनेन प्रकारेण तिसृभिः विभक्तिभिः स्वागतम् इत्यनेन सह अन्वयः भवितुम् अर्हति। अन्ते एकः एव विषयः, भद्र सुस्वागतं ते अस्तु। What is written over here? Su plus स्वागतम्। स्वागतम् इत्यत्र सु इति मूलरूपेण अस्ति, सु प्लस आगतम्। सो सु प्लस आगतम्, सुस्वागतम्। शोभनं शोभनम् आगतम् इत्यादिषु प्रयोगेषु सुस्वागतम् इत्यत्र सु इत्यस्य द्विरुक्तिः भवति, तस्य विशिष्टं किमपि व्याकरणदृष्ट्या प्रयोजनं न वर्तते। So whatever is the meaning of swagatam, the same thing gets mentioned by the word suswagatam, appears a little bit flowery on the face of it. Tatra adhikam swagatam, nyunam swagatam, alpam swagatam etadrisham kimapi nasti. Swagatam ityasya यः अर्थः सः एव सुस्वागतम् इत्यस्य एव अर्थः अस्माभिः ज्ञेयः। स्वागतम् इत्येव शब्दः पर्याप्तः इति अत्र आशयः अस्ति। अनेन प्रकारेण अत्र एतयोः द्वयोः अपि पाठयोः मिलित्वा स्वागतम् इति शब्दस्य अर्थः, तस्य योगे विभक्तिः कीदृशी भवति, तथा च क्रियापदं किं प्रयोक्तव्यम् इति सर्वं चर्चितमस्ति। अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 43-चतुश्चत्वारिंशः च पाठः समाप्तः। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 45 पाठः परिवेशयति इत्यस्य शब्दस्य वाक्ये प्रयोगः कथं भवति तस्मिन् विषये किञ्चित् स्पष्टीकरोति। तत्र मूलः प्रश्नः अयम्, which of these two statements is grammatically valid? माता अन्नं परिवेशयति, mother serves the food, उत माता अन्नेन अतिथिं परिवेशयति, mother serves the guests with the food.
So what is being served? Is it the guests being served with the food, or is it the food being served? Iti prashnaha. I'll give away the answer immediately. उभयथा प्रयोगस्य साधुत्वम् अस्ति तस्मिन्नेव विषये पश्यामः कथं प्रथमः प्रयोगः साधुत्वं प्राप्नोति कथं द्वितीयः प्रयोगः साधुत्वं प्राप्नोति इतोपि कश्चन तृतीयः प्रयोगः अस्ति वा इति सर्वं क्रमेण पश्यामः तत्र परिवेशयति इति धातोः विषये आदौ किञ्चित् जानीमः परि उपसर्गपूर्वकः विष इति धातुः अत्र वर्तते विष the verb behind the word Vishnu Visha iti dhatoho vyaptau to pervade everywhere. That's how Vishnu comes up. To pervade iti samanyah arthah asti parantu asya bhavah arthah santi. To span, to reach out, to serve इति भिन्नैः प्रकारैः अयं शब्दः विशेषरूपेण उपसर्गस्य उपस्थितौ प्रयुज्यते अतः परि प्लस विष इत्यत्र टू रीच आउट इति नो चेत् टू सर्व इति अर्थः स्वीक्रियते चेत् टू whom this serving is done to whom this reaching out is done it is done towards the atithi therefore atithi is the ipsitatamam what we want to achieve by this particular action we want to approach the atithi so atithi is the central part of this action that gets the karma pada कर्तृरीप्सिततमं कर्म इति सूत्रेण अत्र कर्म संज्ञा विधीयते अतः अतिथिः इति कर्मत्वं स्वीकरोति अन्नस्य तत्र किं स्थानम् इति चेत् अन्नं साधनम् अस्ति if there is only anna and not the atithi then the pariveshana will not happen if there is atithi then the pariveshana needs to be done so annam will be brought in ataha anna is just an instrument of reaching out परिव्याप्तेः साधनम् अस्ति अतः तस्य करणत्वं स्वीक्रियते माता अन्नेन अतिथिं परिवेशयति इति साधु प्रयोगः so that's the second प्रयोग present over here माता अन्नेन अतिथिं परिवेशयति अस्मिन् वाक्ये परिवेशयति इत्यस्य अर्थः to reach out to serve इति अस्ति परन्तु धातूनाम् अनेके अर्थाः सन्ति अतः परि उपसर्गपूर्वकः विष इति धातुः अन्नस्य स्थापनम् so serving is not necessarily directly taking it to the end person but putting it on the table is also called serving so annasya sthapanam इति कश्चन अन्यः अर्थः अपि परि उपसर्गपूर्वकस्य विष इति धातोः वर्तते भोजनपात्रे ओदन अपूपादि भोज्यद्रव्याणां स्थापनम् अपि परिवेषणम् एव इति अत्र बालमनोरमायाम् उच्यते अतः माता अन्नं परिवेशयति इति साधुप्रयोगः in this sentence atithi goes into chaturthi karmana yam abhipraiti sa sampradanam this karma anna is for whom it is for that atithi so karmana yam abhipraiti iti vyakhyaya atithi iti shabdasya chaturthi vibhaktihi bhavati mata atithaye annam pariveshayati iti tatra sadhu prayogah bhavitum arhati अनेन प्रकारेण माता अन्नं परिवेशयति इति साधु प्रयोगः तत्र परिवेशयति इति शब्दस्य अन्नस्य स्थापनम् इति अर्थः माता अन्नेन अतिथिं परिवेशयति इति अपि साधु प्रयोगः तत्र परिवेशयति इति शब्दस्य व्याप्तिः टू रीच आउट टू द गेस्ट एंड ऑफर इति अर्थः आङ्ग्लभाषायाम् उभयत्र सर्व इति ट्रान्स्लेशन् कर्तुं शक्यते संस्कृते सूक्ष्मः भेदः अस्ति परिवेशयति इत्यस्य व्याप्तिः इति अर्थः स्वीक्रियते चेत् माता अन्नेन अतिथिं परिवेशयति परिविश इत्यस्य अन्नस्य स्थापनम् इति अर्थः स्वीक्रियते चेत् माता अन्नं परिवेशयति उभयथा प्रयोगस्य साधुत्वम् अस्ति
तत्र तृतीयः अपि कश्चन प्रयोगः प्रायेण भवेत्। परि उपसर्गपूर्वकः विष इति धातुः भोजयति टु फीड इत्यस्मिन् तृतीय अर्थे यदि स्वीक्रियते तर्हि तत्र माता अतिथिम् अन्नं परिवेषयति इति द्विकर्मकः प्रयोगः अपि साधुत्वं प्राप्नोति। द्विकर्मकधातूनाम् अध्ययनं यदा अस्माभिः कृतं तदा वर्गस्य अन्ते मया इदम् उक्तम्। अन्ये अपि द्विकर्मकस्य केचन प्रकाराः सन्ति। णिजन्तप्रयोगे कुत्रचित् द्विकर्मकत्वं भवति। सो भोजयति, दिस् इस् द णिजन्तप्रयोग। अस्मिन् अर्थे यदि परिवेशयति इति स्वीक्रियते तर्हि तत्र द्वे कर्मपदे भवितुम् अर्हतः। माता शिशुम् अन्नं भोजयति, अनेनैव प्रकारेण माता अतिथिम् अन्नं परिवेशयति इति द्विकर्मकः प्रयोगः साधुत्वं प्राप्नुयात् कदा, यदि परि उपसर्गपूर्वक विष इति धातोः भोजयति इति अर्थः स्वीक्रियेत तर्हि। परन्तु तादृशः अर्थः स्वीकृतः न दृश्यते, तादृशाः शिष्टप्रयोगाः न सन्ति, अतः माता अतिथिम् अन्नं परिवेशयति इति द्विकर्मकरूपेण प्रयोगः न करणीयः। सो ऐदर यू से माता अतिथिम् अन्नेन परिवेशयति, और यू से माता अतिथये अन्नं परिवेशयति, परन्तु तत्र द्वयोः कर्मपदयोः आधारेण सामान्यरूपेण प्रयोगः शिष्टैः न कृतः अस्ति, अस्माभिः अपि न करणीयः इति सर्वम् अस्य पाठस्य आशयः अस्ति। So I can now announce that the chapter is complete. However, अस्मिन् पाठे कश्चन एकः विषयः बहु क्लिष्टरूपेण तस्मिन् लेखे उक्तः वर्तते. So there is a small fragment in your book where the statements of Acharya are absolutely cryptic, indecipherable by people at your level. Look at this. This is an exact, photocopy from what appears in your book. शिष्यः पृच्छति, माता अन्नेन अतिथिं परिवेशयति इत्येतस्य वाक्यस्य प्रयोक्तुः आशयः कः? And then Acharya starts speaking something which I don't think anybody of you will understand. If you understand, you are in the wrong class over here. So परिवेशयति इत्यत्र परि उपसर्गपूर्वकः व्याप्त्यर्थकः विश्लुधातुः, अतः परिवेशणं नाम व्याप्तिः, भोजना तु आर्थिकी, परिपूर्वो विषधातुः स्वार्थम् अजहदेव भोजनार्थम् अभिधत्ते, सा किल व्याप्तिः भोजनार्था भवति इति परिवेशणं भोजना इति उपचारः, व्याप्तिश्च अन्नेन भोजनेन वा अभिप्रेयते, तस्मात् माता अन्नेन अतिथिं परिवेशयति इति प्रयोक्तव्यम् इति उच्यते। चारुदेवशास्त्रिभिः वाग्व्यवहारादर्शः इति यत् पुस्तकं लिखितं तस्मिन् पुस्तके एतादृशं विवरणम् अस्ति. So similar statements, not identical, but similar statements are there in that book. So we will go over this paragraph line by line and let me try to explain the meaning of this paragraph. Let me try to explain the meaning of the complex words over here. सामान्यरूपेण अर्थः मया पूर्वमेव उक्तः अस्ति. माता अन्नेन अतिथिं परिवेशयति इत्यत्र परि उपसर्गपूर्वकः विष इति धातुः टु रीच औट् व्याप्तिः अस्मिन् अर्थे प्रयुज्यते. तत्र अतिथि इति ईप्सिततमम् अस्ति, अतः तस्य कर्मसंज्ञा भवति. अन्नम् इति साधनम् अस्ति, अतः तस्य करणत्वं विधीयते इति सर्वं मया पूर्वम् उक्तम् अस्ति. But same thing has been explained, a little more has been explained in slightly complex language. अतः वाक्यं वाक्यं पश्यामः. परिवेशयति इत्यत्र परि उपसर्गपूर्वकः व्याप्त्यर्थकः विषधातुः. सरलं वाक्यं. परिवेशयति इत्यत्र किमस्ति? परि प्लस विष, परि उपसर्गपूर्वकः. Also pay attention to the language. This is the language that we should try to speak in. परि प्लस विष इत्यस्य स्थाने संस्कृतेन यदि वक्तव्यं तर्हि कीदृशं वक्तव्यं? पर्युपसर्गपूर्वकः और परि उपसर्गपूर्वकः व्याप्त्यर्थकः, व्याप्तिः, टू रीच आउट इति अर्थः अस्ति.
तादृशः विष इति धातुः परिवेशयति इत्यत्र प्रयुज्यते। तत्र परि इति उपसर्गेण अर्थे परिवर्तनं न भवति इति आशयः अस्ति। अतः परिवेषणं नाम व्याप्तिः। टू रीच आउट is called pariveshana. Understand this. There is a little reading between the lines to be done. विषधातोः अर्थः व्याप्तिः, परन्तु तत्र अग्रिमे वाक्ये परिवेषणं परि उपसर्गपूर्वकः विषधातुः स्वीकृतः अस्ति। तत्र अर्थे तादृशः भेदः न वर्तते। परि इति उपसर्गस्य उपस्थितौ अपि अर्थस्य केवलं समृद्धिः एव भवति। So reach out versus reach out from all the sides, from all the angles, from all the direction इति अर्थः। तत्र अर्थे समृद्धिः एन्हान्समेंट भवति, परिवर्तनं न भवति इति आशयः। अतः परिवेषणं नाम व्याप्तिः, टू रीच आउट। What is the purpose of reaching out? It is to offer the food. The verb pariveshayati is not used in any other type of reaching out. Like a teacher is reaching out a student to give the knowledge. A dhanika is reaching out the poor to give the money. एतादृशेषु स्थलेषु परिवेशयति इति शब्दः न प्रयुज्यते। यत्र अन्नस्य व्याप्तिः, रीच आउट टू ऑफर द फूड इति आशयः अस्ति, तत्रैव परिवेशयति इति शब्दः प्रयुज्यते। अतः सः किं वदति? भोजनातु आर्थिकी, द intended meaning, arthiki, the intended meaning of the pariveshana, the hetu, the purpose of the pariveshana is bhojana, the act of eating, the act of feeding, that is serving the food. Ataha bhojana tu arthiki. So this is basically what he is trying to say is there is an overloaded meaning. मूलधातोः कः अर्थः? व्याप्तिः इति मूलधातोः अर्थः, परन्तु सन्दर्भं दृष्ट्वा कः अर्थः? भोजनम् इति सन्दर्भं दृष्ट्वा अर्थः। The context of the verb pariveshana is to feed somebody. Offer the food means what? Feed somebody. अतः तत्र अर्थद्वयम् अस्ति. Two meanings have been superimposed on one another. The underlying real meaning of the dhatu is to reach out. The superimposed meaning is to feed or is to offer the food. अग्रे किमुच्यते? परिपूर्वकः विष इति धातुः स्वार्थम् अजहत् एव भोजनार्थम् अभिधत्ते. Swartha means swa artha, own meaning. तत्र अर्थद्वयमस्ति इति मया उक्तम्. तत्र धातोः स्व अर्थः. What is the original meaning of the dhatu? It is to reach out. The new meaning is to feed or to offer the food. When the new meaning comes up, is it destroying the old meaning or is it coexisting with the old meaning? The answer is that it is coexisting with the old meaning. To feed or to offer the food is not in a different sense than vyapti. Both the meanings are coexisting together. Ataha paripurvakaha visha iti dhatuhu swartham, swasya artham ajahat eva. Ajahat means vina tyaktva, without leaving. Ajahat eva. Swartham vina eva tyaktva, without leaving the original meaning, another meaning gets added. Bhojanartham abhidhatte svikaroti इति अर्थः. परिपूर्वकः विष इति धातुः स्वार्थम अजहद एव, without leaving, without throwing away the original meaning of vyapti, bhojanartham abhidhatte, it accepts a new meaning. How can the two meanings coexist together? They can coexist together because the vyapti,
The reaching out is for the bhojana, for the feeding. Sa kila vyaptihi bhojanartha bhavati. The reaching out is for the feeding. Therefore, the two meanings are closely related. One does not throw away another. Paripurvakaha vishadhatuhu swartham ajahad eva bhojanartham abhidatte sa kila vyaptihi. That primary meaning bhojanartha bhavati, it is for the auxiliary meaning. So both meanings are related. Iti परिवेषणं भोजना इति उपचारः. So परिवेषणं इत्यत्र bhojana becomes the auxiliary meaning and gets associated with the original meaning. Upachara means secondary, implied meaning, not the primary meaning. So bhojana iti implied meaning, it gets associated with the primary meaning. Same thing is being explained in a different way to bring the karana karaka in between. Vyaptihi cha annena bhojanena va abhipriyate. When the two meanings are closely associated with each other, what is the role of each of them? Vyapti is the main meaning. The newly added meaning acts as a karana. Vyaptihi annena abhipriyate. The anna is used as the sadhana for that vyapti. So vyaptihi annena abhipriyate. Tasmat माता अन्नेन अतिथिं परिवेषयति इति प्रयोक्तव्यम्. अत्र तदेव मया स्पष्टीकृतमस्ति. पठामः. परिवेषयति इत्यत्र परि उपसर्गपूर्वकः विष इति मूलः धातुः, व्याप्तिः इति तस्य अर्थः. अतः परिवेषणम् इत्यस्य मूलः अर्थः व्याप्तिः. इयं व्याप्तिः भोजनस्य हेतुना अन्नस्य विषये क्रियते. अतः भोजनम् इति तत्र लक्ष्यार्थः, implied meaning, गौणः अर्थः. The text uses the word upachara for that. इत्युक्ते परि उपसर्गपूर्वकः विष इति धातुः स्वस्य व्याप्तिः इति अर्थम् अत्यक्त्वा एव भोजनम् इति द्वितीयम् अर्थम् अपि स्वीकरोति. अस्य भोजनस्य साधनम् अन्नम्. अतः अत्र अन्नस्य करणत्वं स्वीक्रियते. माता अन्नेन अतिथिं परिवेषयति इति प्रयोगः अत्र साधुत्वं प्राप्नोति. So this is a pretty complex part at the level of Bhashapaka 1. This is the only small fragment that has been presented in your book in a little bit of advanced language. Atra ashayah tu saralah eva mata annena atithim pariveshayati इत्यत्र परि उपसर्ग पूर्वकस्य विषधातोः व्याप्तिः इति अर्थः स्वीक्रियते. तत्र भोजनम् इति नूतनः अर्थः लक्ष्यार्थरूपेण गौणत्वेन तत्र आगच्छति. तस्य अर्थस्य किं करणम् इति चेत् अन्नेन इति तस्य करणम्. अतः माता अन्नेन अतिथिं परिवेषयति इति प्रयोगः अत्र साधुत्वं प्राप्नोति. यथा मया पूर्वम् उक्तं, माता अन्नं परिवेषयति इति प्रयोगः अपि साधु. तत्र परिवेषयति इत्यस्य अर्थः अन्नस्य स्थापनम् इति क्रियते. अनेन प्रकारेण माता अन्नेन अतिथिं परिवेषयति तथा च माता अन्नम् अतिथये परिवेषयति इत्येतयोः द्वयोः अपि वाक्ययोः साधुत्वम् अत्र अस्मिन् पाठे उक्तं वर्तते. अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 45 पाठः समाप्तः. भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 46 पाठः अवतरति इत्यस्य धातोः सकर्मकता अस्ति वा, अस्ति चेत् कथम् अस्ति इत्यस्मिन् विषये किञ्चित् स्पष्टीकरोति. तत्र अवतरति इत्यत्र अव उपसर्गपूर्वकः तृ इति धातुः
So let's focus on the tru dhatu first and then we will bring the upasarga ava. So tru, प्लवन तरणयोः इति धातुपाठे तस्य निर्देशः क्रियते. प्लवन इति एकः अर्थः, तरण इति अपरः अर्थः. So he says प्लवन तरणयोः अर्थद्वयं प्रामुख्येन. तत्र तरण इत्युक्ते पारगमनं, टु क्रॉस. अस्मिन् अर्थे अयं धातुः सकर्मकः अस्ति. Because as soon as you say to cross, the question is crosses what? So kim tarati. So Ramaha Gangam tarati. Ramaha Yamunam tarati. Ramaha Samsararnavam tarati. So to cross something. So atra taranam इत्यस्मिन् अर्थे अयं धातुः सकर्मकरूपेण स्वीक्रियते. Plavana is to simply swim or float. So what swim or what float इति तत्र उत्तरं नास्ति. अतः to swim, to float इत्यस्मिन् अर्थे अयं धातुः अकर्मकः अस्ति. रामः गङ्गायां तरति means he swims inside Ganga. So गङ्गा शब्दस्य अत्र अधिकरणत्वं स्वीक्रियते. रामः गङ्गायां तरति इति प्रयोगः भवति. अनेन प्रकारेण तृ इति धातुः द्वयोः अर्थयोः प्रयुज्यते. तत्र प्लवनम् इत्यस्मिन् अर्थे अकर्मकत्वं, तरणम् इत्यस्मिन् अर्थे सकर्मकत्वम्. इदानीम् अव उपसर्गस्य विषये. अव उपसर्गपूर्वकः तृ इति धातुः अधोगमनम् इत्यस्मिन् अर्थे प्रयुज्यते. So अवतरति, आरोहति and अवतरति. Everybody knows this. परन्तु तत्र कः विषयः? गमनम् इति अस्ति. This includes a motion. And as soon as the gama dhatu comes in, the sthalam becomes a karmapada and it gets a dvitiya. Ramaha gramam gacchati. Grama ityasya dvitiya किमर्थं भवति? तस्य कर्मत्वम् अस्ति. So as soon as gamana kriya tatra bhavati, sthalasya atra karmatvam sambhavati. Just like how Ramaha gramam gacchati ityatra grama shabdasya karmatvam asti, tathaiva adhogamanam इत्यत्रापि स्थलस्य कर्मपदं स्वीक्रियते. अतः देवदत्तः कूपम् अवतरति इति साधुप्रयोगः. He descends to the well. देवदत्तः कूपम् अवतरति इति साधुतरप्रयोगः इति वदामः. तरतेः सकर्मकत्वात् अवतीर्णा निमग्नाम् इत्येव साधु. तत्र चारुदेवशास्त्रिभिः एकम् उदाहरणं दत्तमस्ति. निमग्नाम् अवतीर्णा, तत्रापि कर्मत्वेन तस्य निर्देशः कृतः दृश्यते. तदेव साधु इति तैः उक्तमस्ति. साहित्ये अपि बहवः प्रयोगाः सन्ति. मालतीमाधवे अपि नाम अवतीर्णः असि बाणगोचरम्. बाणगोचरम् अवतीर्णः, तत्र कर्मत्वम् अस्ति. कौबेर दिग्भागमपास्य मार्गम् आगस्त्य मुष्णांशु इव अवतीर्णः. सो मार्गम् अवतीर्णः इत्यत्र पुनरेकवारं कर्मत्वं प्रयुक्तं दृश्यते. मेघपदवीम् अवतीर्णौ स्वः. सर्वत्रापि कर्मत्वम् अत्र प्रयुक्तं दृश्यते. अनेन प्रकारेण बहुषु स्थलेषु अव उपसर्गपूर्वकः तृ इति धातुः सकर्मकरूपेण स्वीक्रियते. तत्र स्थलस्य कर्मत्वम् अस्ति. परन्तु यथा प्रायेण सर्वैः ज्ञायते, कारकाणि विवक्षतः भवन्ति. So sometimes there is no intention of calling it as a karma. We want to refer to it as a adhikarana. So kupe avatarati. So he descends inside the kupa. Atah yatra karmanah avivaksha is basically you don't want to deal with it as a karma. Karmanah avivaksha asti. तत्र साहित्ये कुत्रचित् सप्तमी प्रयुक्ता दृश्यते. मुनिकन्या च सा शापात् तस्यां जातौ अवातरत्. So she descended into that jati. So tatra into that jati, in a certain family इति आशयः. So jati इत्यस्य तत्र अधिकरणत्वं स्वीक्रियते. कस्मिन् अवतितीर्षति ते पुण्यभाजि प्रदेशे हृदयम्. So कस्मिन् अवतितीर्षति, अत्रापि सप्तमेः प्रयोगः दृश्यते. अनेन प्रकारेण
अव उपसर्गपूर्वकः तृ इति धातुः सामान्यरूपेण कर्मत्वेन एव प्रयुक्तः दृश्यते, परन्तु कुत्रचित् यत्र कर्मणः अविवक्षा अस्ति तत्र स्थलस्य अधिकरणे अपि निर्देशः कृतः दृश्यते इति सर्व अस्य पाठस्य आशयः। अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः षट्चत्वारिंशः पाठः समाप्तः। किञ्च अत्रैव अस्माकं प्रकरणानाम् आवल्यां विद्यमानं विभक्तिविचारः इति प्रकरणम् अपि समाप्तम्।